श्री सुब्रह्मण्याष्टोत्तरशतनामस्तोत्रं स्कन्दो गुहः षण्मुखश्च पालनेत्रसुतः प्रभुः पिङ्गडकृत्तिकासूनुः शिखिवाहो द्विषड्भुजः द्विषण्णेत्रः शक्तिधरः पिशिताशप्रभञ्जनः तारकासुरसंहारी रक्षो बलविमर्दनः मत्तः प्रमत्तोन्मत्तश्च सुरसैन्यसुरक्षकः देवसेनापतिः प्राज्ञः कृपाळुर्भक्तवत्सलः उमासुतः शक्तिधरः कुमारः क्राञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः गणस्वामी सर्वस्वामी सनातनः अनन्तशक्तिरक्षोभ्यः पार्वतीप्रियनन्दनः गङ्गासुतः शरोद्भूता आहुतः पावकात्मजः जृम्बः प्रजृम्बः उज्जृम्बः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिरहर्पतिः अग्निगर्भः शमेगर्भो विश्वरेतः सुरारिः हरिद्वर्णः शुभकरः वटुश्च वटुवेशभृत् पूषागभस्तिर्गहनः चन्द्रवर्णः कलाधरः मायाधरो महामायी कैवल्यः शङ्करात्मजः विश्वयो विश्वयोनिरमेयात्मा तेजोनिधिरनामयः परमेष्टिपरब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्या भर्ता च महासारस्वतावृतः आश्रिताखिलदाता चोरघ्नोरोगनाशनः अनन्तमूर्तिरानन्दः शिखण्डे कृतकेतनः डम्बः परमडम्बश्च महाडम्बो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो मृतः प्राणः प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तास्य श्यामकन्दरः सुब्रह्मण्यो गुहप्रीतो ब्रह्मण्यो ब्राह्मणप्रियः ब्राम्हन वंशवृद्धिकरो वेदवेद्यो क्षयफलप्रदः इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रम्